त्रिंशस्तवकम्। वृत्तेन सा निसर्गतो धृतेन नित्यमानने सितेन शीतशैलजास्मितेन शन्तनोतु मे। प्रतिक्षणं विनश्वरानये विसृज्य गोचरान् समर्चयेश्वरीं मनो विविच्य विश्वशायिनी। विशुद्धदर्पणेन वा विधारिते हुदाम्ब मे अयि प्रयच्छ सन्निधिं निजेव पुष्यगात्मजे। पुरस्य मध्यमाश्रितं सितं यदस्ति पङ्कजम् अजाण्डमूल्यमस्तु ते सुरार्चिते तवासनम्। अखण्डधारया द्रवान्नवेन्दु शेखरप्रिये मदीयभक्तिजीवनं दधातु तेऽम्बपाद्यताम्। विवासनौघमानसप्रसादतोऽयमम्ब मे समस्तराज्ञिहस्तयोरनर्घ्यमर्घ्यमस्तु ते। महेन्द्रयोनिचिन्तनाद्भवन् भवस्य वल्लभे महारसोरसस्त्वया निपीयतां विशुद्धये। सहस्रपत्रपङ्कजद्रवत्सुधाजलेन सा सहस्रपत्रलोचना पिनाकिन्योऽभिषिच्यते। ममार्जितं यदिन्द्रियैः सुखं सुगात्रिपञ्चभिः तदम्ब तुभ्यमर्पितं सुधाख्या पञ्चकायताम्। वसिष्ठगोत्रजन्मना द्विजेन निर्मितं शिवे इदं शरीरमेव मे तवास्तु दिव्यमंशुकम्। विचित्रसूक्ष्मतन्तुभृन्ममेयमात्मनाडिका सुखप्रबोधविग्रहे मखोपवीतमस्तु ते। महद्विचिन्वतो मम स्वकीयतत्त्ववित्तिजम् इदं तु चित्तसौरभं शिवे तवास्तु चन्दनम्। महेशनारिनिःश्वसन् तथायमुच्छ्वसन् सदा तवानिशं समर्चको ममास्तु जीवमारुतः। विपाककालपावकप्रदीप्तपुण्यगुग्गुलुः सुवासनाख्यधूपभृद्भवत्वयं ममाम्बते। गुहावतारमुनिना महेश्वरी प्रदीपिता इयं प्रबोधदीपिका प्रमोददायिक्यास्तु ते। इमामयि प्रियात् प्रियां महारसामहङ्कृतिं निवेदयामि भुज्यतामियं त्वया निरामये। सरस्वती सुधायते मनो दधाति पूगतां हृदेव पत्रमम्बिके त्रयं समेत्यतेप्यते। विनीलतो यदान्तरे विराजमानविग्रह निजाविभूतिरस्तु ते तटिल्लता प्रकाशिका। स्वरोऽयमन्तरम्बिके द्विरेफवत्स्वरः सदा ममाभिमन्त्यधिसुमं ददाति देवि तेऽङ्घ्रये। तवार्चनं निरन्तरं यतो विधातुमस्म्यहं न विश्वनाथपत्नि ते विसर्जनं विधीयते। वियोग इन्दुधारिणा न चेह विश्वनायिके मदम्बसोऽत्र राजते तटिल्लताशिकान्तरे। इदं शरीरमेककं विभाव्य नव्यमन्दिरं विहारमत्र सेश्वरा भवानि कर्तुमर्हसि। जडेष्विवालसेष्विव प्रयोजनं न निद्रया विहर्तुमेव याच्यसे हृदीश सत्मराग्नि मे। अयं तवग्रिमः सुतश्रितो मनुष्यविग्रहं तनूजवेश्मसौष्ठवं मृडानि पश्य कीदृशम्। गणेशितिर्महाकवैरसौ प्रमाणिकावली। मनोऽम्बुजे महेश्वरी प्रपूजने कुसभ्यताम्।